ओम नमो भगवते वासुदेवाय। दशमस्कंधः अथ द्वात्रिंशोऽध्यायः। इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः। तासा माविरभूच्छौरिः स्मयमानमुखाम्बुजः पीताम्बरधरः स्रग्वी साक्षान्मनमथमन्मथः। तं विलोक्यागतं प्रेष्ठं प्रीत्युत्फुल्लदृशो बलाः उत्तस्थुर्युगपत्सरवास्तन्वः प्राणमिवागतम्। काचित्कराम्बुजं सौरेर्जगृहेऽञ्जलिना मुदा काचिद्दधार तद्बाहू मनसे चन्दनरूषितं। काचिदञ्जलिना गृह्णात् तन्वीताम्बूलचर्वितं। एका तदङ्घ्रिकमलं सन्तप्तास्तनयोरधात्। एका भ्रुकुटिमाबध्य प्रेमसंरम्भविह्वला घ्नती वैक्षत्कटाक्षेपैः सन्दष्टदशनच्छदा। अपरा निमिषदृग्भ्यां जुषाणा तन्मुखाम्बुजम् आपीतमपि न तृप्यत् सन्तस्तच्चरणं यथा। तं काचिन्नेत्ररन्ध्रेण हृदि कृत्य निमील्य च पुलकाङ्ग्युपगुह्यास्ते योगीवानन्दसंप्लुता। सर्वास्ताः केशवालोकपरमोत्सवनिर्विताः जहुर्विरहजं तापं प्राज्ञं प्राप्य यथा जनाः। ताभिर्विधूतशोकाभिर्भगवानच्युतो वृतः। व्यरोचताधिकं तात पुरुषः शक्तिभिर्यथा। ताः समादाय कालिन्द्या निर्विश्य पुलिनं विभुः विकसत्कुन्दमन्दार सुरभ्यनिलषट्पदं। शरच्चन्द्रांशुसन्दोह ध्वस्तदोषातमः शिवं कृष्णाया हस्ततरला चितकोमलवालुकाम्। तद्दर्शनाह्लादविधूतहृद्रुजो मनोरथान्तं श्रुतयो यथाययुः। स्वैरुत्तरीयैः कुचकुङ्कुमाङ्कितैः रचे कृपन्नासनमात्मबन्धवे। तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तर्हृदि कल्पितासनः। चकाशगोपी परिषद्गतोर्चितस् त्रैलोक्यलक्ष्मेकपदं वपुर्दधात्। सभाजयित्वा तमनङ्गदीपनं सहासलीले क्षणविभ्रमभ्रुवा संस्पर्शनेनाङ्ककृताङ्घ्रिहस्तयोः संस्तुत्य ईषत् कुपिता बभासिरे। गोप्य ऊचुः भजतोऽनुभजन्त्येक एक एतद्विपर्ययं। नो भयांश्च भजन्त्येक एतन्नो ब्रूहि साधु भोः। श्रीभगवानुवाच मिथो भजन्ति ये सख्यः स्वार्थैकान्तोद्यमाहिते। न तत्र सौहृदं धर्मः स्वार्थार्थं तद्धि नान्यथा। भजन्त्यभजतो ये वै
करुणाः पितरो यथा धर्मो निरपवादोत्र सौहृदं च सुमध्यमाः भजतोऽपि न वै केचित् भजन्त्यभजतः कुतः आत्मा रामाह्याप्तकामा अकृतज्ञा गुरुद्रुहः नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीषामनुवृत्तिवृत्तये यथा धनुलब्धधने विनष्टे तच्चिन्तयान्यन् निभृतो न वेद एवं मदरथोज्झितलोकवेद स्वानां हि वो मयि अनुवृत्तये बलाः मया परोक्षं भजतातिरोहितं मा सूयितुं मार्हथ तत्प्रियं प्रियाः न पारयेहं निरवाद्यसंयुजां स्वसाधुकृत्यं विबुधायुषापि वः या मा भजन् दुर्जरगेह शृङ्खलाः संवृश्च तद्वः प्रतियातु साधुना ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीसांत्वनम् नाम द्वात्रिंशोऽध्यायः श्रीकृष्णार्पणमस्तु।